नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। विमानयात्रायां चिटिकाभाडाविषये परिधिं निश्चित्य केन्द्रसर्वकारः आदेशः अकरोत्। आदेशात् परं वर्धितमूल्ये विमानयात्रिकानां वर्धितचिटिकामूल्यं प्रत्यर्पणं कर्तुम् एर् इण्डिया सङ्घः निश्चिकाय। नूतनकेन्द्रनयात् परं कोविड कालात् परमेव केन्द्र सर्वकारः इदं प्रथमतया विमानयात्रा भाडा विषये परिधिं निश्चिनोति। आभ्यन्तर विमानयात्रा भाडा 18,000 उपरि न आगच्छेत्। 500 किलोमीटर् दूरं यावद् यात्रार्थं 500-7,000 यावद् मूल्यमेव परिधिं निश्चिकाय। 500 किलोमीटर् प्रभृति 1,000 किलोमीटर् यावद् 12,000 रूप्यकाणि, 1,000 किलोमीटर् प्रभृति 1,500 किलोमीटर् यावद् 15,000 रूप्यकाणि, 5,000 उपरि किलोमीटर् दूरे 18,000 यावद् भाडा एव विमानसङ्घैः स्वीकर्तव्यम् इति केन्द्रसर्वकारः निरदिशत्। बीन्स् इति शाकम् अत्यन्तं आरोग्यप्रददायकमिति नूतन പഠനം പോഷകസമൃദ്ധമിदं തന്തുഭിः सम्पन्नं भवति। रक्तस्य शर्करः परिमाणं नियन्त्रितुं शक्ये अस्मिन् विटामिन् मिनरल्स् प्रभृतीनि समृद्धानि सन्ति। कोपर् मूलकस्य सान्निध्यात् रक्तप्रवाहं सुगमं कर्तुं प्रतिरोधशेषिं वर्धितुमपि शक्यते। समृद्धं विटामिन् B1 नाडीव्यूहप्रवर्तनान् सुकरं कर्तुं पर्याप्तं च भवति। अस्थिनां दृढतां कर्तुं पाण्डुतायाः परिहारं च भवति। धन्यवादः।